पूज्य पृथ्वी भृता जाते लोके पापधधधारण पर्वतो नीलो गे चूज्य स्वस्थ नाद क्षमा यं परेती च विश्वात्मा सहस्रकणस्वराट सग्रहर्क्षगणोऽपेतः सोऽयं कनकपर्वतः आत्मानं अनुते श्रेष्ठं वरिष्ठं च धराभृतां सर्वेषामहमेवाग्र्यो नास्ति लोक्येषु मत्समः एवं मानाभिमानं तम् स्फृत्वा च वासो मयोज्जितः अस्तु नैता वताकृत्यं तपोबलवतां नग प्रसंगतो मयोक्तं ते गमिष्यामि निजं गृहं इति श्रीमद्देवी भागवते महापुराणे अष्टादश सहस्त्रयाम संहितायां दशमस्कंधे विन्ध्योपाख्यानवर्णनम् नाम द्वितीयोऽध्यायः अथ तृतीयोऽध्यायः सूतवाच एवं समुपदेश्यायम् देवर्षि परमस्वराट् जगामब्रह्मणो लोकं स्वैरश्चारी महामुनिः गते मुनि वरे विंध्य चिन्ताम लेभे नपायिनि नैव शान्तिं सलेभे च सदांत कृत शोचनह कथं कथम त्वत्र मे कार्यं कथम् मेरुं जयम यहं नैव शान्तिं लभेनापि मे मानसे भवेत् धिलं मे पौरुषं धिक् स्मृतं पूर्वैर्महात्मभिः एवं चिन्तयमानस्य विन्ध्यस्य मनसि स्फुटम् प्रादुर्भूतामतिकार्ये कर्तव्ये दोषकारिणी मे रुप्रदक्षिणां कुर्वन् नित्यमेव दिवाकरः सग्रहक्षणशगनोपेतः सदा दृप्ययं नगः तस्य मार्गस्य संरोधं करिष्यामि निजैकरैः तदा निरुद्धोध्युमणिः परिक्रामेत् कथं नगम् एवम मार्गे निरुद्धेतु मया दिनकरस्य च भग्न दर्पो दिव्यनगो भविष्यति विनिश्चयम् एवम निश्चिंत निश्चित्य विंध्याद्रिः खं स्पर्शन बवृधे भुजैः महोन्नतैः शृङ्गवरैः सर्वं व्याप्य व्यवस्थितः कदो देष्यति भास्वांस्त्वम् रोदयेष्याम्यहं कदा एवं सच्चिन्तयानस्य साव्य साव्यतीयाय शर्वरीम् प्रभात विमलंज्ञे दिशो वितिराको भानोरुद गिरौ प्रकाशते स्म विमल नभो भानुक शुभ विकासं नलिनीभेजे मेलनम् च कुमुद्वती स्वाणि कार्याणि सर्वे च लोकासमुपतस्थिरे हव्यं कव्यं भूतबलिं देवानां च प्रवर्धयन्

दिशं नूनं विहाय च यां यां गन्तुं ततस्तूर्णं प्रतस्ते कमलाकरः न शाकाग्रतो गन्तुं ततो नूरु जपत् अणूरुर्वाच भानो मानोन्नतो विन्ध्यो निरुध्य गगनं स्थितः स्पर्धते मेरुणा प्रेप्सु स्तद्धतां च प्रदक्षिणां सुतो वाच अणोरुवाक्यमकर्ण्य सवित्ताह्यासचिन्तयन् अहो गगनमार्गोऽपि रुध्यते चाति विस्मयः प्रायशोण किम् कुर्यात् उत्पथे वत्मणि स्थितः निरुद्धो नो वाजिमार्गो दैवम् हि बलवत्तरम् राहुबाहुग्रहव्यग्रो यक्षणं नावतिष्ठते सच्चरं रुद्धमार्गोऽपि किं करोति विधिर्बली एवं च मार्गे समृद्धे लोका सर्वे च सेश्वराः नान्वविन्धन्तशरणं कर्तव्यं नान्वपद्यत चित्रगुप्तादयः सर्वे कालं जानन्ति सूर्यतः समृद्धो विन्ध्यगिरिणा अहो दैव विपर्ययः यदा सविता गिरिणा स्पर्धया तदा नष्ट स्वाहा स्वधाकारो भोजहत्